ಭಾರತವರ್ಷಸ್ಯ ದಕ್ಷಿಣಸ್ಯಾಂ ದಿಶಿ ವಿಭಾಸಮಾನಃ ವಿಭಾಂಡಕಮುನಿ ತದಾತ್ಮಜ ಋಷ್ಯಶೃಂಗ ತಪಃಪ್ರಭಾವ ಪರಿಭೂಷಿತಃ ತುಂಗಾತರಂಗ ಸಮಾಲಿಂಗಿತಃ ಶೃಂಗಗಿರಿನಾಮಾಯಂ ಪುರವಿಶೇಷೋ ವಿರಾಜತೆ. ಸನಾತನ ಧರ್ಮಸ್ಯ ಪುನರುದ್ಧಾರ ವಿಧಾತಾರಃ ಶ್ರೀ ಶಂಕರ ಭಗವತ್ಪಾದಾಃ ಮಂಡೂಕ ಭುಜಂಗಯೋಃ ಸ್ವಭಾವವೈರಿಣೋಃ ಸಂಘವಿಶೇಷಂ ಆಲಕ್ಷ್ಯ ಶಾರದಾಂ ಭೋಜವದನಾಂ ಶಾರದಾಂ ದಕ್ಷಿಣಾಂನಾಯ ಪೀಠಂಚ ಇಹ ಪ್ರತ್ಯತಿಷ್ಠಿಪನ್. ಷಟ್ತ್ರಿಂಶತ್ತಮಾನಾಂ ಪೀಠಾಧೀಶ್ವರಾಣಾಂ ಜಗದ್ಗುರುಣಾಂ ಶ್ರೀ ಭಾರತೀತೀರ್ಥ ಮಹಾಸ್ವಾಮಿನಾಂ ಆಶಿಷಃ ಸಂಪ್ರಾಪ್ಯ ಶೃಂಗೇರಿ ನಗರಸ್ಯ ಅನತಿದೂರೆ ಮೆಣಸೆ ಇತ್ಯಾಖ್ಯೆ ಪ್ರದೇಶೆ ದೇಶಸ್ಯ ಪ್ರಧಾನಮಂತ್ರಿಚರಃ ಶ್ರೀ ರಾಜೀವ ಗಾಂಧಿ ಮಹೋದಯಃ ಇಮಂ ಪರಿಸರಂ ಸಮಾರಭತ. दश एकरे परिमिते विशाले प्रदेशे संस्थापितस्यास्य परिसरस्य मुख्यं भवनं भारती इति नामाङ्कितं, यत्र प्राशासनिकं शैक्षिकं च कार्यं प्रवर्तते. भवनस्य दक्षिणपार्श्वे मीमांसा विद्याशाखा, वेद-वेदाङ्ग-वेदभाष्यविद्याशाखा, नव्य-न्यायविद्याशाखा, श्री शारदा बालिकाच्छात्रावासः इत्येतानि स्थानानि विद्यन्ते. वामपार्श्वे श्री ऋष्यशृंग बालकच्छात्रावासः निर्मितः. मुख्यभवनस्य पृष्ठतः अतिथिगृहं क्रीडाङ्गणं च वर्तेते. यदा पूर्वप्रधानी अस्मान् द्रष्टुं शृङ्गगिरिं समायासीत् तदा तत्सन्निधौ विषयोऽयम् अस्माभिः प्रास्तूयत. स च महत्या श्रद्धया अस्माकं मनसि वर्तमानमिमं सङ्कल्पं नितराम् अन्वमोदिष्ट यथा वा अयं सङ्कल्पः फलेगृहिर्भूयात् तथा यतिष्ये इति प्रतिज्ञासीत्. अस्य च विद्यापीठस्य स्थापनम् अभूत्. इदमेव अस्माकं मनसः नितरां प्रमोदं जनयति. जगद्गुरूणां श्री श्री भारतीतीर्थ महास्वामिनां संकल्पमनु भूतपूर्व प्रधानमन्त्रिणः श्रीमतः राजीव गांधी महोदयस्य उपक्रमेण 1919तमे वर्षे राजीव गांधी नाम अयं परिसरः प्रादुरभूत्. 1719तमे वर्षे तदानीन्तन राज्यपालानां जगद्गुरूणां च समक्षं पूर्वछात्राणां नानाप्रदेश समामन्त्रितानां विद्वत्तल्लजानाम् उपस्थितौ रजतमहोत्सवः सुसम्पन्नः. अस्य 25 वर्षाणि व्यत्यगुः. 26 वर्षे विद्यापीठमिदं पदं निदधाति. इत्थमेव अस्य विद्यापीठस्य इतः 25 वर्षोत्तरं स्वर्णोत्सवो भविष्यति. तथैव 100 वर्षोत्तरं शतमानोत्सवोऽपि भविष्यति. केन्द्रीय संस्कृत विश्वविद्यालये परिसरेषु अस्मिन्नेव परिसरे मीमांसा विद्याशाखा वर्तते. युवमहोत्सवेषु अस्माकं राजीव गांधी परिसरः नवकृत्वः प्रथमस्थानेन विजयवैजयन्तीं प्राप्नोत्. राष्ट्रीय शिक्षानीतेः अनुसारं पाठ्यक्रमः तत्र तावत् शास्त्रीस्तरे वर्षत्रयात्मकः पाठ्यक्रमः, शास्त्रीप्रतिष्ठास्तरे वर्षचतुष्टयात्मकः पाठ्यक्रमः, आचार्यस्तरे एकवर्षात्मकः वर्षद्वयात्मकश्च पाठ्यक्रमः
शिक्षाशास्त्रिस्तरे वर्षद्वयात्मकः पाठ्यक्रमः च निर्धारितो वर्तते। शास्त्रिस्तरस्य शास्त्रीप्रतिष्ठास्तरस्य च पाठ्यक्रमे स्वशास्त्रीयविषयः, स्वशास्त्रसम्बद्धविषयः, स्वशास्त्रेतरविषयः, भाषादक्षता, सङ्गणकविज्ञानं, नैतिकमूल्याधारितशिक्षा, कौशलाधारितशिक्षा, पर्यावरणविज्ञानं, पाण्डुलिपिसम्पादनं, प्रशिक्षुतासेवा च अन्तर्भवति। एवमेव आचार्यस्तरस्य पाठ्यक्रमे स्वशास्त्रीयविषयः, आधुनिकपरम्परागतविषयः, पाठ्येतरगतिविधयः, शोधपरकविषयः, प्रशिक्षुतासेवा च अन्तर्भवति। व्याकरण, न्याय, मीमांसा, वेदान्त, ज्यौतिष, साहित्य, वेदभाष्याख्यासु विद्याशाखासु शास्त्री आचार्य विद्यावारिधि इत्युपाधिं प्राप्तुम् अवसराः वर्तन्ते। कक्षासु अधीतानां विषयाणां कप्राकभावस्य परिपालनसम्भवात्। राज्य राष्ट्रस्तरीय शास्त्रभाषणशलाका नाटक यौमहोत्सव राष्ट्रीय संस्कृत विद्यापीठीय प्रातिभादिस्पर्धासु आहत्य 5 वर्षेषु 2,100 प्रथमस्थानानि, 49 द्वितीयस्थानानि, 40 तृतीयस्थानानि इति आहत्य 5 वर्षेषु 91 स्थानानि परिसरेण प्राप्तानि। दक्षिणाम्नाय शृङ्गेरी शारदापीठसञ्चालित श्रीमद्भगवद्गीता कण्ठपाठ परीक्षायां जगद्गुरूणां सन्निधौ जायमानायां परिसरीयछात्रे योगिता डी छत्रे, श्रीनिधि एम् भट्ट च उदतरताम्। गीताजयन्ती दिने परिसरछात्रैः भगवद्गीतापारायणम् अनुष्ठीयते। श्रीरामनवमीम् उपलक्ष्य 3 दिनेषु छात्रैः अध्यापकैश्च अखण्डरामायणपारायणम् अहोरात्रं यावत् समाप्ति अनुष्ठीयते। प्रतिवर्षं संस्कृतदिवसमुपलक्ष्य संस्कृतोत्सवः शृङ्गेरी श्रीमठे जगद्गुरूणां सन्निधौ आचर्यते। प्रतिवर्षं वार्षिकोत्सवे जगद्गुरवः परिसरमागत्य अनुग्रहभाषणम् आशीर्वचनं प्रदाय अनुगृह्णन्ति। सर्वे अध्यापकाः ICT माध्यमेन पाठयितुं सक्षमाः। वेदान्तविद्याशाखायां तन्त्रांशनिर्माणे छात्रान् प्रोत्साहयन्ति। तन्त्रांशनिर्माणाय आधुनिकविषयाध्यापकेन सङ्गणकसम्बन्धि प्रशिक्षणं दीयते। IKS द्वारा शब्दकल्पद्रुमादिपरियोजनायां 2 पर्याययोः आहत्य 26 छात्राः सफलतया परियोजनाः समाप्य एकैकेन छात्रेण 40,000 उपकारवेतनत्वेन 10,000 इतरव्ययत्वेन इत्याहत्य 13,00,000 धनं स्वीकृतम्। सम्प्रत्यपि न्यायविद्याशाखायां 20,00,000 परियोजना IKS द्वारा सम्प्राप्ता। छात्राः तेनाली शास्त्रपोषितसभा, अहमदनगरस्थ दत्तात्रेयदेवस्थानं, तिरुमलतिरुपतिदेवस्थान पुण्यपत्तनस्थ शास्त्रोत्तेजकसभाभिः सञ्चाल्यमानासु परीक्षां ददतः वर्तन्ते। परिसरीय सांस्कृतिकसमित्या नाटकप्रशिक्षणं छात्रेभ्यः दीयते। व्याकरणछात्रैः सूचनाफलके प्रतिदिनं शब्दान् जानीमहे इति नाम्ना कश्चित् शब्दः परिचाय्यते। अत्र अध्यापकाः विविधाभिः संस्थाभिः सम्मानिताः।
स्वच्छभारताभियाने छात्राः अध्यापकाः कर्मचारिणश्च आत्मानं व्यापारयन्ति। 29/9/2021 दिनाङ्के ये निरीक्षणं सम्पन्नं। नूतनशैक्षिकभवनं निर्माणे वर्तते। एवमेव प्रतिवर्षं वार्षिकोत्सवम् उपलक्ष्य नानाविधाः सांस्कृतिकाः, शैक्षिकाः, क्रीडात्मकाः स्पर्धाः आयोज्यन्ते। परीक्षा पे चर्चा, संविधानदिनं, राज्योत्सवः, स्वातन्त्र्योत्सवः, गणराज्योत्सवः, गुरुपूर्णिमा, मातृभाषादिनं, योगदिनम् इत्यादिकमपि छात्राणां विकासाय आयोजिताः। छात्राणां सामाजिकहितचिन्तनबुद्धिजागरणाय रक्तदानशिबिरादिकमपि आयोजितम्। परिसरः छात्राणां सर्वतोमुखविकासार्थं बहुविधकार्यक्रमान् अनुतिष्ठति। एषु कार्यक्रमेषु वाग्वर्धिनीपरिषद्द्वारा प्रतिसप्ताहं गुरुवासरे छात्राणां शास्त्रज्ञानविकासाय प्रश्नोत्तरसहितभाषणकार्यक्रमः आयोज्यते। छात्राः स्वाभीष्टं विषयमाश्रित्य भाषन्ते। अनेन छात्राणां वाक्कौशलविकासेन सह शास्त्रवाक्यार्थकरणसामर्थ्यस्यापि विवृद्धिः जायते। छात्राणां शास्त्रज्ञानाय अध्यापकानां वाक्यार्थः वाक्यार्थपरिषद्द्वारा क्रियते। पुनश्च राष्ट्रस्तरीयविदुषां विशेषोपन्यासः शारदाविशिष्टव्याख्यानमालाख्य विशिष्टकार्यक्रमेण आयोज्यते। प्राशासनिकक्षेत्रे बयोमेट्रिक, डिजिटल डिस्प्ले पैनल विथ कैमरा एंड स्पीकर्स, डिजिटल नोटिस बोर्ड, कंप्यूटर, स्कैनर, प्रिंटर, सीसीटीवी, वैफै इत्येतानि उपयुज्यन्ते। नेट, स्लेट, NTA स्पर्धात्मकपरीक्षानिमित्तं विशिष्टप्रशिक्षणं दीयते।